इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः कृष्णप्रसादोपाध्यायः। आदौ मुख्यवार्ताः। अरुणाचलप्रदेशराज्यस्य अन्तःस्थलेभ्यः नूतनानि नामानि निर्दिष्टुं चीनदेशस्य निरन्तरं निराधारम् असङ्गतञ्च प्रयत्नं भारतदेशः स्पष्टतया निराकृतवान्। सैन्यत्रयप्रमुखैः अद्य राष्ट्रपतिना द्रौपदी मुर्मू इत्यनया सह मिलित्वा ऑपरेशन सिन्दूर इति विषयं ज्ञापितवन्तः। भारतस्य ऑपरेशन सिन्दूर इत्यभियानं रक्षाक्षेत्रीयैः अन्ताराष्ट्रियविशेषज्ञैः निर्णायकसैन्यविजयत्वेन प्रशंसितमस्ति। उत्तरप्रदेशस्य जेवर विमानस्थानं निकषा एकस्य सेमीकण्डक्टर इति अर्धचालकेत्यस्य उद्योगस्य संस्थापनाय अनुमोदनं केन्द्रसर्वकारेण कृतमस्ति। अपि च न्यायाधीशः भूषण रामकृष्ण गवैः भारतस्य सर्वोच्चन्यायालयस्य 52तम मुख्यन्यायाधीशत्वेन अद्य प्रातः राष्ट्रपतिभवने समायोजिते विशेषसमारोहे शपथवचनं स्वीकृतवान्। अथ वार्ताः विस्तरेण। अरुणाचलप्रदेशराज्यस्य अन्तःस्थलेभ्यः नूतनानि नामानि निर्दिष्टुं चीनदेशस्य निरन्तरं निराधारम् असङ्गतञ्च प्रयत्नं भारतदेशः स्पष्टतया निराकृतवान्। प्रसारमाध्यमेषु समागतप्रश्नानामुपरि प्रतिक्रियारूपेण विदेशमन्त्रालयस्य प्रवक्ता रणधीर जयसवाल इत्येषः पुनः उक्तवान् यत् एतादृशाः क्रियाः पूर्णतया अस्वीकार्याः सन्ति तथा च भारतीयसुसङ्गतसिद्धान्तानुगुणञ्च साक्षात् विरुद्धमस्तीति। अरुणाचलप्रदेशः भारतस्य अभिन्नः अविभाज्यश्च अङ्गः आसीत् अस्ति सर्वदा च भविष्यतीति स्पष्टं निर्विवादञ्चास्ति। यथार्थं परिवर्तयितुं तस्य पुनः नामकरणं न शक्यते इति सः सबलं प्रतिपादितवान्। सैन्यत्रयप्रमुखः जनरल अनिल चौहानः, सेनाध्यक्षः जनरल उपेन्द्र द्विवेदी, वायुसेनाप्रमुखः ए.पी. सिंह, नौसेनाध्यक्षश्च एडमिरल दिनेश के. त्रिपाठी च अद्य राष्ट्रपतिना द्रौपदी मुर्मू इत्यनया सह मिलित्वा ऑपरेशन सिन्दूर इति विषयं ज्ञापितवन्तः। एकस्मिन् सामाजिकजालपुटप्रकाशने राष्ट्रपतिः सशस्त्रबलानां साहसस्य समर्पणस्य च प्रशंसाम् अकरोत्। आतङ्कवादं विरुध्य भारतस्य प्रतिक्रिया उल्लेखनीयास्तीति च सा उक्तवती। भारतस्य ऑपरेशन सिन्दूर इत्यभियानं रक्षाक्षेत्रीयैः अन्ताराष्ट्रियविशेषज्ञैः निर्णायकसैन्यविजयत्वेन प्रशंसितमस्ति, यस्मिन् प्रमुखः अमेरिकीयसैन्यवयोवृद्धः जॉन स्पेन्सरः अपि अस्ति। एप्रिल मासस्य 22 दिनाङ्के पहलगाम इति क्षेत्रे कृतक्रूराक्रमणस्य उल्लेखं कुर्वन् स्पेन्सरः अभियानमिमं द्रुतं सुनिर्दिष्टञ्चेति उक्तवान्। सः परमाणोः मृथाभयं विरुध्य प्रधानमन्त्रिणः नरेन्द्रमोदिनः दृढां स्थितिं प्राशंसयत्। यत्र उक्तमासीत् यत् भारतदेशः आपदां न सहति तथा च सुनिर्दिष्टतया दृढनिश्चयेन च प्रतिक्रियां करोतीति सन्देशमपि सः अधोरेखितवान्। सः अवदत् यत् भारतदेशः प्रतीकारार्थं युद्धं न कुर्वद्दासीत्, सः प्रतिरोधाय युद्धं कुर्वन् आसीदिति। सः एतदपि अवदत् यत् भारतस्य संयमः दुर्बलता न अपितु परिपक्वता अस्तीति। ऑस्ट्रिया देशस्य विमानयानविश्लेषकः लेखकश्च टॉम कूपर इत्येषः अपि भारतस्य प्रतिक्रियां क्लियर कट विक्ट्रीति इत्युक्ते स्पष्टविजयमिति वर्णितवान्। एकस्मिन् सामाजिकजालपुटे श्री कूपर इत्ययम् अवोचत् यत् पाकिस्तानस्य युद्धविरामं प्रति अग्रे गमनस्य निर्णयः भारतस्य श्रेष्ठसैन्यप्रतिक्रियायाः प्रत्यक्षं प्रमाणम् आसीदिति। संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज ऑन एआईआर चलदूरभाषीयतन्त्रांशे अपि उपलब्धो भविष्यति।
उत्तरप्रदेशस्य जेवर विमानस्थानं निकषा एकस्य सेमीकण्डक्टर इति अर्धचालकेत्यस्य उद्योगस्य संस्थापनाय अनुमोदनं केन्द्रसर्वकारेण कृतमस्ति। अद्य नवदिल्ल्यां सामाजिकान्तर्जालीय पटले सूचनाप्रसारणमन्त्री अश्विनी वैष्णवः अवदत् यत् अस्य एकस्य प्रवर्गस्य संस्थापनं HCL फॉक्सकॉन इत्येतयोः संयुक्तोद्यमेन सह इंडिया सेमीकण्डक्टर मिशनेत्यस्यान्तर्गतं भवति। सः अवदत् यत् अस्य संयन्त्रस्य निर्माणं प्रतिमासं 20,000 यावत् वेफर्स् इत्यस्योत्पादनाय अस्ति। निर्माणोत्पादनक्षमता च प्रतिमासं 37 मिलियन यूनिट् इति अस्ति। सः अवदत् यत् जेवर इत्यस्य नूतनम् अर्धचालकसंयन्त्रं 700-300 कोटि रूप्यकाणां निवेशम् आकर्षयिष्यति। आज प्रधानमंत्री श्री नरेंद्र मोदी जी ने कैबिनेट में सेमीकंडक्टर यूनिट, जो भारत का छठा सेमीकंडक्टर यूनिट बनेगा, वो जेवर उत्तर प्रदेश में बन रहा है, उसको अप्रूव किया है। अब तक 5 सेमीकंडक्टर के यूनिट्स इंडिया सेमीकंडक्टर मिशन के तहत अप्रूव होने के बाद में बहुत तेजी से उसमें कंस्ट्रक्शन चल रहा है उन 5 में, और एक का प्रोडक्शन इस वर्ष 2025 से स्टार्ट हो जाएगा। श्री वैष्णवः अवदत् यत् 5 अर्धचालकसंयन्त्राणि पूर्वमेव निर्माणस्य उन्नते स्तरे सन्ति, तथा च एतैः 6 संयन्त्रैः सह भारतं सामरिकदृष्ट्या महत्वपूर्णस्य अर्धचालकोद्योगस्य विकासाय स्वयात्रायाम् अग्रे गच्छति। सः अवदत् यत् 70,200 शैक्षणिकसंस्थासु 70 नवोद्योगेषु च छात्राः उद्यमिनश्च नूतनानाम् उत्पादनानां विकासाय विश्वस्तरीय नवीनतम विनिर्माण प्रौद्योगिकीषु कार्यं कुर्वन्ति। अब तक 270 यूनिवर्सिटीज एंड 70 स्टार्टअप्स में वर्ल्ड के लेटेस्ट जो सेमीकंडक्टर डिजाइन की टेक्नोलॉजीज होती है वो सब वहां पे हैंड्स ऑन ट्रेनिंग के लिए दी गई है। और अब तो एक और स्टेप लिया, माइक्रो कंट्रोलर और उसका पूरा बॉक्स का एक किट बना के नाउ दैट विल बी गिवन टू ऑल द यूनिवर्सिटीज सो दैट स्टूडेंट्स कैन एक्चुअली मेक न्यू प्रोडक्ट्स, अपने आप नए एक्सपेरिमेंट करके नए तरह के प्रोडक्ट बना सके स्टूडेंट्स, वैसा ध्यान में रखा गया है। और ये जो सेमीकंडक्टर की ट्रेनिंग एकेडमिक इंस्टीट्यूशंस में हुई उसका रिजल्ट अब दिखने लगा है। न्यायमूर्तिः भूषण रामकृष्ण गवईः भारतस्य सर्वोच्च न्यायालयस्य 52तम मुख्य न्यायाधीशत्वेन अद्य प्रातः राष्ट्रपति भवने समायोजिते विशेष समारोहे शपथवचनं स्वीकृतवान्। राष्ट्रपतिना द्रौपदी मुर्मुवर्यया च शपथवचनं ग्राहितम्। न्यायाधीशः VR गवई पूर्व मुख्य न्यायाधीशस्य संजीव खन्ना इत्यस्य उत्तराधिकारी अभवत्। येन ह्यः मुख्य न्यायाधीश कार्यालयः त्यक्तः। समारोहेऽस्मिन् उपराष्ट्रपतिः जगदीप धनखडः, प्रधानमन्त्री नरेन्द्र मोदी, केन्द्रस्य अनेके मन्त्रिणः, सर्वोच्च न्यायालयस्य न्यायाधीशाः च भागम् अगृह्णन्। सीमा सुरक्षाबलस्य एकः सैनिकः पूर्णं कुमार शॉ पञ्जाबराज्यस्य फिरोजपुर क्षेत्रे अनवधानेन अन्ताराष्ट्रिय सीमा पारं कृत्वा एप्रिल मासस्य 23तमे दिनाङ्के पाकिस्तानी रेंजर्स द्वारा निगडितः आसीत्। सः अद्य प्रातः भारतं प्रत्यागतवान्। राष्ट्रपतिपदासीनया द्रौपदी मुर्मू इत्यनया डॉ अजय कुमारं संघ लोक सेवायोगस्य अध्यक्षः नियोजितः। कार्मिक प्रशिक्षण विभागात् निर्गतादेशानुसारं डॉ कुमारस्य कार्यकालः तस्मिन्नेव दिने आरप्स्यते यस्मिन् दिने सः आयोगाध्यक्षरूपेण प्रभारं स्वीकरिष्यति। डॉ कुमारः 85-19तम वर्षवर्गस्य केरल संवर्गस्य सेवानिवृत्तः भारतीय प्रशासनिक सेवा पदाधिकारी अस्ति। सः पूर्वं 19-2000तम वर्षस्य अगस्त मासात् 22-2000तम वर्षस्य अक्टोबर मासपर्यन्तं रक्षा सचिवरूपेणापि कार्यं कृतवान्। भारतसर्वकारेण नवदेहल्यां पाकिस्तानदेशीयः एकः अतिरिक्तः कर्मकरः पाकदूतावासे अस्तीति घोषितः। अनुमन्यते यत् सः व्यक्तिगतरूपेण आधिकारिकस्थित्यानुपयुक्तेषु कार्येषु भागं ग्रहीतुम् अस्तीति। विदेशकार्यमन्त्रालयः एकस्मिन् वक्तव्ये अवदत् यत् सः पाकिस्तानीजनः 24 होराभ्यन्तरे एव भारतात् बहिः गच्छेदिति। इति वार्ताः।